बिल्वाष्टकम्। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्मपापसंहारम् एकबिल्वं शिवार्पणम् त्रिशाकैर्बिल्वपत्रैश्च अच्छिद्रः कोमलैः शुभे तव पूजां करिष्यामि एकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम् काशीक्षेत्रनिवासं च कालभैरवदर्शनम् प्रयागे माधवं दृष्ट्वा एकबिल्वं शिवार्पणम् तुलसीबिल्वनिर्गुण्डी जम्बिरामलकं तथा पञ्चबिल्वमिति ख्याता एकबिल्वं शिवार्पणम् तटाकं धननिक्षेपं ब्रह्मस्थाप्यं शिवालयं कोटिकन्यामहादानम् एकबिल्वं शिवार्पणम् दन्त्यश्वकोटिदानानि अश्वमेधशतानि च कोटिकन्यामहादानम् एकबिल्वं शिवार्पणम् सालग्रामसहस्राणि विप्रान्नं शतकोटिकम् यज्ञकोटिसहस्राणि एकबिल्वं शिवार्पणम् अज्ञानेन कृतं पापं ज्ञानेनापि कृतं च यत् तत्सर्वं नाशमायातु एकबिल्वं शिवार्पणम् एकैकबिल्वपत्रेण कोटियज्ञफलं लभेत् महादेवस्य पूजार्थम् एकबिल्वं शिवार्पणम् अमृतोद्भववृक्षस्य महादेवप्रियस्य च मुच्यन्ते कण्टकाघाता कण्टकेभ्यो हि मानवाः। ॐ तत्सत्।